ओम सर्वेभ्यः नमस्कारः। मान्यः अमरकोशः इत्यस्य ग्रन्थस्य स्वाध्यायः अस्माभिः आरप्स्यते इति यथा भवतां सर्वेषां सूचना अस्ति एव, तदनुसारम् अद्य अहम् अस्याः कक्षायाः तत्र आरम्भात् पूर्वम् उपोद्घातः भवतु, अतः उपोद्घातत्वेन कानिचन वचनानि भवतां पुरतः उपस्थापयितुम् अहम् उद्युक्तः अस्मि। यथा भवन्तः जानन्ति एव यत् वयं नामलिङ्गानुशासनम् इत्याख्यं ग्रन्थं पठिष्यामः, यस्य अपरं नाम भवति अमरकोशः इति। अस्य मङ्गलपद्यम् अथवा मङ्गलाचरणत्वेन श्लोकः इत्थम् अस्माभिः द्रष्टुं शक्यः ग्रन्थे। यस्य ज्ञानदया सिन्धोः अगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च इत्येवं प्रकारेण। अस्य सामान्यतया अन्वयं किञ्चित् अस्य अर्थचर्चां च कृत्वा अग्रे गच्छामः। यस्य अगाधस्य ज्ञानदयासिन्धोः अनघाः गुणाः सन्ति सः धीराः श्रिये च अमृताय च सेव्यताम् इति अस्य श्लोकस्य अन्वयः भवति। अत्र विशिष्टार्थं तु तावत् वयं कक्षायामेव द्रक्ष्यामः। ततः परम् अत्र सामान्यतया वदामि चेत् यः ज्ञानदया सिन्धुरूपः अगाधः वर्तते परमात्मा, यस्य च सर्वेपि गुणाः अनघाः नाम पापरहिताः निर्दुष्टाः वर्तन्ते, तादृशः सः धीराः। धीराः इत्यत्र आकारान्त पुल्लिङ्गशब्दः भवति। धीराः धीरौ धीराः विश्वपा इति वत्। सः धीराः श्रिये च अमृताय च, नाम श्रीः लक्ष्मीः, अमृतं नाम मोक्षः इति अमृतत्वम्। अतः इत्यनयोः सम्प्राप्त्यै सः परमात्मा अस्माभिः युष्माभिः सर्वैः सेव्यताम् इति अस्य मङ्गलपद्यस्य सामान्य अर्थः मया कृतः। विशिष्टार्थं तु तावत् कक्षायां द्रक्ष्यामः इत्युक्तमेव। मान्यः कस्यापि ग्रन्थस्य अध्ययनात् पूर्वं यदि तत्र अस्माभिः अनुबन्धचतुष्टयस्य चर्चा कृता स्यात् तर्हि ग्रन्थस्य अध्ययनम् इतोपि सुचारुरूपेण प्रवर्तते, तत्र नास्ति संशयः। यदि तु अनुबन्धचतुष्टयमिदम् अस्माभिः न चर्च्येत, केवलम् अमरकोशग्रन्थमादाय एव इदं, परन्तु कमपि ग्रन्थं यदि पठामः तस्मात् पूर्वम् अनुबन्धचतुष्टयस्य चर्चा आवश्यकी भवति। अतः उपोद्घातसत्रे अस्मिन् अहम् अनुबन्धचतुष्टयस्यापि चर्चां तत्र भवतः पुरतः करिष्यामि। सर्वादौ तावत् कः नाम अनुबन्धः इति चेत् तत्र विज्ञैः अथवा अभियुक्तैः अथवा विद्वद्भिः तत्र अनुबन्धस्य लक्षणम् इत्थं क्रियते। शिष्यप्रवृत्तिप्रयोजकजिज्ञासाजनकत्वम् अनुबन्धत्वम् इति। नाम अनुबन्धः कः भवति चेत् ये शिष्याः सन्ति, नाम ये अध्येतारः वर्तन्ते, तेषां प्रवृत्तिः भवतु, तेषां या अध्ययने प्रवृत्तिः वर्तते, ग्रन्थः तैः पठ्येत, ग्रन्थाध्ययने तेषां प्रवृत्तिः स्यात्, तादृशप्रवृत्तेः प्रयोजिका भवति या जिज्ञासा। मया ज्ञातव्यं, मया अस्मिन् ग्रन्थे किम् अस्ति, एतेन ग्रन्थेन मया किं प्राप्स्यते इति एतादृशी जिज्ञासा यदा भविष्यति तदा एव अध्ययने प्रवृत्तिः भवति। अतः एतादृशजिज्ञासायाः प्रयोजिका भवति, नाम प्रयोजयति या प्रवृत्तिः, क्षन्तव्य, तादृशी प्रवृत्तिः या प्रवृत्तिः जिज्ञासां प्रयोजयति, जिज्ञासायाः प्रयोजिका भवति, तादृशजिज्ञासायाः जनकः भवति अनुबन्धः। अर्थात् अयम् अनुबन्धः तादृशीं जिज्ञासाम् उत्पादयति कस्मिंश्चित् अध्येतरि, तेन कथमग्रे अध्येतव्यं वर्तते, किम् अध्येतव्यं वर्तते, किमर्थम् अध्येतव्यं वर्तते, किं तत्र प्रयोजनं वर्तते इति सर्वः अपि विषयः अनुबन्धेन स्पष्टः भवति मान्यः। तदेव मया अत्र सरलैः वचोभिः उक्तं। शिष्याणां या अध्ययने प्रवृत्तिः, तस्याः प्रवृत्तेः प्रयोजिका भवति या जिज्ञासा, तां जिज्ञासां जनयन्ति एते चत्वारः अनुबन्धाः। अनुबन्धाः सन्ति मान्याः चत्वारः।
तत्र प्रथमः विषयः, द्वितीयः प्रयोजनं, तृतीयः सम्बन्धः, चतुर्थश्च भवति तत्र अधिकारी इति। एवं चेत् अस्मिन् अमरकोशः इत्याख्ये ग्रन्थे कः विषयः भवति इति चेत् अत्र भवन्ति शब्दाः। समीचीनं। न केवलं शब्दाः, परन्तु शब्दानाम् अर्थोऽपि अत्र सङ्कलितः वर्तते ग्रन्थकारेण। न केवलं शब्दानाम् अर्थः, परन्तु तच्छब्दः कस्मिन् लिङ्गे वर्तते, स्त्रीलिङ्गे वर्तते वा, पुल्लिङ्गे वर्तते वा, नपुंसकलिङ्गे वर्तते वा इति एतस्य विषयस्य ज्ञानम् अनेन ग्रन्थेन भवति। किञ्च वस्तुतः कस्यापि भाषायाः ज्ञानार्थम् अस्माकं सविधे शब्दानां ज्ञानं प्रधानतया अपेक्षितं भवति। न केवलं शब्दस्य रूपस्य एव ज्ञानम्, अपितु शब्दानां यः अर्थः भवति, सः शब्दानां कस्मिन् सन्दर्भे कः अर्थः भवति इति अस्माभिः तत्र ज्ञातव्यं भवति। संस्कृतभाषायां तावत् शब्दानां लिङ्गज्ञानमपि महत्त्वं भजते, यतः लिङ्गव्यवस्थाधीना तत्र वाक्यसंरचना भवति। यां च वाक्यसंरचनां वयं शब्दज्ञानं, शब्दानां च लिङ्गं ज्ञात्वा प्राप्तुं शक्नुमः, अथवा तां शब्दरचनां वयं कर्तुं शक्नुमः। अतः एषः भवति अत्र विषयः। प्रायशः संस्कृतवाङ्मयस्य अखिलोऽपि शब्दः यः अस्ति, सः शब्दः अस्मिन् कोशे तत्र निवेशितः वर्तते ग्रन्थकारेण इति तस्य प्रयासः वर्तते। अतः अत्यन्तम् उपयोगी अयं ग्रन्थः भवति। अनेन ग्रन्थेन, अस्य ग्रन्थस्य अध्ययनेन किं प्रयोजनम् इति चेत्, अनायासेन, नाम विना आयासेन, विना कष्टेन शब्दानाम् अर्थस्य अवगमनं भवति। अत्र प्रयोजनं, नाम इदं प्रयोजनं भवति, अस्य ग्रन्थस्य अध्ययने इदं प्रयोजनं भवति। शब्दः यदि ज्ञातः, शब्दस्य अर्थश्च यदि ज्ञातः, तर्हि विषयोऽपि ज्ञातः भवति। अतः शब्दस्य अर्थं ग्राहयति अयं ग्रन्थः। तृतीयः अनुबन्धः भवति सम्बन्धः। कस्तावत् अत्र सम्बन्धः इति चेत्, सम्बन्धो नाम अत्र प्रतिपाद्य प्रतिपादकभावसम्बन्धः, अर्थात् जन्यजनकभावसम्बन्धः भवति। समीचीनं। प्रतिपाद्यः नाम जन्यः, समीचीनं। प्रतिपादकः नाम जानकः इति, समीचीनं। नाम एतत् सरलतया एव अवगच्छन्तु। शब्दार्थज्ञानमत्र प्रतिपाद्यं भवति, जन्यं भवति। नाम एतस्य ग्रन्थस्य तत्र नाम एतस्य ग्रन्थस्य स्वाध्यायेन शब्दार्थज्ञानस्य प्राप्तिः। तर्हि तच्छब्दार्थज्ञानस्य प्रतिपाद्यभूतस्य जनकः अथवा प्रतिपादकः कः इति चेत् स्वयम् अमरकोशग्रन्थः एव भवति। समीचीनं। तर्हि एतादृशः ग्रन्थस्य ग्रन्थस्थविषयस्य च अत्र सम्बन्धः भवति। कस्तावत् अधिकारी अत्र इति चेत्, शब्दार्थज्ञानस्य यः कोऽपि जिज्ञासु भवति, सः अत्र अधिकारी भवति। यथा भवन्तः सर्वे एतावत् बृहत्सङ्ख्याकाः अत्र एतां कक्षां प्रति आगताः सन्ति, अतः निश्चयेन काचित् जिज्ञासा भवतां मनस्सु वर्तत एव। या जिज्ञासा भवतः सर्वान् अत्र प्रवर्तयन्ती वर्तते। अतः भवन्तः जिज्ञासवः सन्ति इति कारणात् भवन्तः एव तत्र अधिकारिणः वस्तुतः सन्ति। जिज्ञासां विना या कापि विद्या अधिगन्तुं न शक्यते। अत एव उच्यते श्रद्धावान् लभते ज्ञानम् इति। अतः एषः भवति चतुर्थः अनुबन्धः, यत्र अधिकारित्वं चर्चितं। मान्याः आयान्तु। इदानीम् अस्य कोशग्रन्थस्य तत्र गात्रं कियद् वर्तते, नाम अत्र अस्य आकारः, अत्र कियन्तः श्लोकाः वर्तन्ते इति वयं पश्यामः। अत्र काण्डत्रयं भवति, प्रथमकाण्डं, द्वितीयकाण्डं, तृतीयकाण्डम् इत्येवं। काण्डं नाम तद् एकप्रकारेण अध्यायविभागः, स्थूलविभागः ग्रन्थस्य वर्तते। चैप्टराइजेशन् इति वयं वक्तुं शक्नुमः। तत्र प्रथमे काण्डे तावत् 10 वर्गाः सन्ति। स्वर्गवर्गः, व्योमवर्गः, दिग्वर्गः, कालवर्गः, धीवर्गः, शब्दादिवर्गः, नाट्यवर्गः, पातालवर्गः, नरकवर्गः, वारिवर्गः। अत्र एतावन्तः श्लोकाः अपि सन्ति। तेषां संख्या मया भवतां सौकर्यार्थं लिखिता वर्तते। आहत्य 10,300 श्लोकाः अस्मिन् प्रथमे काण्डे, अर्थात् 10 आद्येषु 10 वर्गेषु भवति।
मान्यः वयं तावत् अस्य अमरकोशग्रन्थस्य प्रथमे चरणे अस्मिन् आद्यवर्गत्रयस्य 42 श्लोकान् एव पठिष्यामः प्रथमे चरणे। तदुत्तरम् अत्र अस्माभिः परीक्षा करिष्यते, परीक्षायाः प्रारूपं, परीक्षायाः प्रकारः, तत्सर्वम् अनुपदमेव अग्रे वयं सूचयिष्यामः। द्वितीयं काण्डम् अत्र पश्यन्तु, तत्र अस्मिन् अपि 10 वर्गाः भवन्ति। भूमिवर्गः, पुरवर्गः, शैलवर्गः, वनौषधिवर्गः, सिंहादिवर्गः, मनुष्यवर्गः, ब्रह्मवर्गः, क्षत्रियवर्गः, वैश्यवर्गः, शूद्रवर्गश्च। क्रमशः येषां श्लोकानामपि संख्या भवत्सौकर्यार्थमत्र दत्ता वर्तते, येन भवतां ग्रन्थगात्रः किञ्चित् सुपरिचितः स्यात्। अस्मिन् द्वितीये काण्डे तावत् 31 श्लोकाः वर्तन्ते। तृतीयं काण्डं भवति, अत्र तस्मिन् 5 वर्गाः विलसन्ति। तत्र प्रथमः वर्गः तावत् विशेषनिघ्नवर्गः, द्वितीयः सङ्कीर्णवर्गः, तृतीयः नानार्थवर्गः, चतुर्थः अव्ययवर्गः, पञ्चमस्तावत् लिङ्गादिसङ्ग्रहवर्गः। एवं भवति। एवमत्र श्लोकाः भवन्ति। आहत्य 80-चतुश्शतं श्लोकाः इह वर्तन्ते। काण्डत्रयस्यापि आहत्य सर्वान् श्लोकान् यदि पश्यामः तर्हि 1,विंशत्युत्तरपञ्चशतादधिकसहस्रं श्लोकाः अस्मिन् ग्रन्थे भवन्ति मान्याः। तादृशः अयम् अमरकोशग्रन्थः। अत्र वर्गाणां नामकरणं, तत्र प्रथमे काण्डे अपि द्वितीये काण्डे अपि वर्गाणां नामकरणं किमर्थम् इदमेव नाम विशेषनिघ्नवर्गः, सङ्कीर्णवर्गः, नानार्थवर्गः इत्यादि नामकरणं किमर्थं कृतं वर्तते, तत्तु वयम् अनुपदमेव अग्रे द्रक्ष्यामः। इदानीम् उपोदघात प्रसङ्गः आरब्धः वर्तते, अतः कोशकारस्य किञ्चित् परिचितिरपि भवतु, अर्थात् परिचयोऽपि भवतु इति कृत्वा ईषदेव उच्यते। अत्र यद्यपि मतभेदाः सन्ति, इदमित्थन्तया अद्यावधि यः कोऽपि वक्तुं न शक्तः यत् अमरकोशः क्वत्यः इति। चन्द्रगुप्तद्वितीयस्य समये अर्थात् चतुर्थे शताब्दे एषः जातः इति केचन अभिप्रयन्ति। केचन तु विक्रमादित्यस्य समकालीनः एव अयम्, अर्थात् सप्तमे शताब्दे जातः वर्तते इति अभिप्रयन्ति। बौद्धः एषः आसीत् इति केचन कथयन्ति, केचन कथयन्ति एषः जैनः आसीत्, केचन कथयन्ति एषः पौराणिकः आसीत्। अस्तु, बौद्धो वा स्यात्, जैनो वा स्यात्, पौराणिको वा स्यात्, वैदिको वा स्यात्, अस्माकं कृते तु सर्वस्मात् पूर्वम् एषः संस्कृतज्ञः आसीत्। संस्कृताय तादृशं कार्यं कृतवान् यत् कार्यं भूतो न भविष्यति। यद्यपि तत्सत्यम्, अत्र सङ्कलिताः शब्दाः न नूतनाः, ततः प्रागपि संस्कृतवाङ्मये आसन् इति सत्यं वर्तते। परन्तु एतेषां शब्दानां प्रकरणशः बन्धनं कृत्वा एकस्मिन्नेव ग्रन्थे अत्यन्तं सरलेन अपि च प्रभाविक्रमेण सः एतान् शब्दान् उपनिबद्धवान् इति तु अस्ति विशेषः। अन्यथा वस्तुतः अहं मादृशः जनः यदि वदेत्, अमरकोशकारः तु महान् वैयाकरणः आसीत्। सः विद्याजात्या वस्तुतः मूलतः वैयाकरणम् एव आसीत्। कुत इति चेत् अमरकोशविषये एकम् आभरणकमपि विद्वत्सु प्रसिद्धं वर्तते। अमरसिंहः पापीयान् सर्वं भाष्यमचूचुरुत् इति। अर्थात् अमरकोशकारः नाम व्यङ्ग्यत्वेन तत्र पापी इत्युच्यते। नाम अमरकोशकारः तादृशः अस्ति यः समग्रं भगवतः महर्षेः पतञ्जलेः समग्रं महाभाष्यं चोदितवान्। नाम अमरकोशे ये शब्दाः उक्ताः वर्तन्ते तेषां सङ्कलनं तेन महाभाष्यग्रन्थादेव कृतं वर्तते। सर्वापि युक्तयः, लिङ्गज्ञानं, संख्या, तत्र शब्दानां नियतलिङ्गज्ञानं, शब्दानां वचनज्ञानम् अथवा वचनसङ्कलनं, तत्सर्वमपि तेन आकरग्रन्थात्, महाभाष्यग्रन्थात् सङ्कलितं वर्तते। परन्तु तदीयम् इदं कार्यं नितान्तं संस्कृतलोकाय उपयोगी भवति इति यः पठति सः जानाति। कथम् अनायासेनैव शब्दानां सङ्कलनं तत्र बुद्धौ जायते, न्यूने काले जनः पण्डितायते च। अस्तु मान्याः, अग्रे पश्यन्तु। पाठनप्रारूपं नाम अत्र कथं पाठयिष्यते तदर्थम् अहं किञ्चित् अधिकं तु न, यतः उपोदघातसत्रम् इदं वर्तते, अतः किञ्चिदिव अत्र वदामि चेत्, यथा तत्र प्रथमकाण्डस्य प्रथम एव श्लोकः प्रथमवर्गस्य स्वरव्ययं स्वर्गनाक त्रिदशालयाः सुरलोकोद्यो दिवौ द्वे
स्त्रियां क्लीबे त्रिविष्टपम् इत्येवं श्लोकोच्चारणं करिष्यते। श्लोकोच्चारणानन्तरम् अत्र पदच्छेदः करिष्यते। यथा अत्र स्वः इति पदं वर्तते, अव्ययम् इति द्वितीयं पदं, ततः स्वर्गनाक त्रिदिवत् त्रिदशालयाः इति पदान्तरं वर्तते, समस्तपदं वर्तते। अस्य समस्तपदस्य विग्रहः अपि प्रदर्शयिष्यते। ततः सुरलोकः इति एकं पदं, द्यो दिवौ इति एकं पदं भवति प्रथमद्विवचनान्तं, द्वे इति अपरं पदम् अस्ति, स्त्रियाम् एकं पदम् अस्ति, क्लीबे एकं पदम् अस्ति, त्रिविष्टपम् इत्येवं रीत्या पदच्छेदः करिष्यते प्रतिश्लोकं। किञ्च यथा उदाहरणाय एतं श्लोकमहं किञ्चित् इह व्याख्यातुकामः। स्वरव्ययम् अर्थात् अत्र अस्मिन् श्लोके स्वर्गस्य नामानि अथवा स्वर्गस्य पर्यायशब्दाः उक्ताः वर्तन्ते। तेषु प्रथमः शब्दः प्रयुक्तः वर्तते स्वः। अत्र स्वर् इति भवति, रेफस्य विसर्गः जायते, स्वः इति अत्र सन्धिकारणात् तत्र रेफः तथैव तिष्ठति, अव्ययं तस्मिन् आगत्य सम्मिलितं भवति। तर्हि स्वः, स्वः नाम एकं पदं वर्तते, स्वर्गार्थे वर्तते। इदं पदम् अव्ययं वर्तते। अव्ययं किं भवति तत्सर्वम् अग्रे अस्माभिः चर्चिष्यते। सामान्यः परिचयः अव्ययस्य भवतां स्यादेव, यथा च, वा, ह, इति, अपि इत्यादीनि अव्ययानि तत्र प्रसिद्धानि वर्तन्ते। किञ्च अत्र पश्यन्तु, अपि च अव्ययम् अस्ति, अव्ययस्यापि लक्षणं वर्तते। यथा भाष्यकृता उक्तं तत्र सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न व्येति तदव्ययम्, अर्थात् सर्वत्र सर्वासु विभक्तिषु वचनेषु लिङ्गेषु एक समानरूपेण यद् भवति तद् अव्ययं भवति। अतः स्वः इति अव्ययम् अस्ति। ततः स्वर्गः, नाकः, त्रिदिवः, त्रिदशालयः इति अकारान्त पुल्लिङ्गशब्दाः वर्तन्ते। पुल्लिङ्गे एव एते वर्तन्ते। अपि च कथं ज्ञायते एते शब्दाः पुल्लिङ्गे सन्ति, तत्र कोशकारेण आदौ एव मम अस्मिन् अमरकोशग्रन्थे शब्दानां लिङ्गं भवद्भिः कथं ज्ञातव्यम् इत्यपि तेन प्रकारः सूचितः वर्तते। तस्य प्रकारस्यापि वयं विस्तरेण चर्चां अग्रे करिष्यामः। ततः सुरलोकः अकारान्तपुल्लिङ्गशब्दः भवति, रामवतरूपाणि भवन्ति। द्यो दिवौ, अत्र द्वौ शब्दौ भवतः। द्यो शब्दः ओकारान्तः अस्ति, किञ्च दिव शब्दः तत्र वकारान्तः अस्ति। द्वे नाम एते द्वे द्यो दिवौ स्त्रियां नाम स्त्रीलिङ्गे भवतः। द्यो शब्दः यथा गोशब्दस्य रूपाणि भवन्ति तथा अस्य रूपाणि भवन्ति। द्यौः, द्यावौ, द्यावाः एवं रीत्या रूपाणि भवन्ति। दिव शब्दस्य किञ्चित् रूपभेदः भवति। द्यौः, दिवौ, दिवः एवं रीत्या भेदः भवति, परन्तु शब्दद्वयमपि स्त्रियां पश्यन्तु कथं गतति। स्त्रियां नाम स्त्रीलिङ्गे अस्ति, परन्तु कस्मिन् अर्थे? स्वर्गार्थे। समीचीनं, स्त्रीलिङ्गे अस्ति। त्रिविष्टपम् इति च शब्दः, इति पदमपि स्वर्गार्थे एव अस्ति, परन्तु तत् नपुंसकलिङ्गे भवति। क्लीबशब्दस्य अर्थः भवति नपुंसकलिङ्गम्। अतः एतादृशं वयं नाम प्रतिपदं पदस्य नाम श्लोके विद्यमानानां पदानां पदच्छेदं, किञ्च किं पदं कस्मिन् अर्थे वर्तते, कस्मिन् लिङ्गे वर्तते, कस्मिन् लिङ्गे तस्य शब्दस्य किं लिङ्गं वर्तते, अपि च स्वयम् अस्माभिः, अधुना तु अहं पाठयामि अथवा अग्रे पाठयिष्यामि इति कृत्वा भवन्तः ज्ञास्यन्ति, परन्तु भवन्तः स्वयं कथम् अमरकोशस्य पङ्क्तिं पठित्वा ज्ञातुं शक्नुवन्ति एषः शब्दः तत्र पुल्लिङ्गे अस्ति अथवा स्त्रीलिङ्गे वर्तते अथवा नपुंसकलिङ्गे वर्तते इति सर्वमपि ज्ञानं वयम् अनुपदमेव करिष्यामः। विस्तरेण तावत् अग्रे वयं पठिष्यामः एव। अपि च यत्र अपेक्षा भविष्यति तत्र वयं व्याकरणदृष्ट्या अपि तत्र शब्दानां व्युत्पत्तिं चिन्तयिष्यामः पाठकानां जिज्ञासानुसारेण। अस्तु मान्याः, तर्हि एषा कक्षा, कथम् एषा कक्षा आयोक्ष्यते इति चेत् एषा कक्षा अन्तर्जालमाध्यमेन आयोक्ष्यते, इंटरनेट माध्यमेन एव भविष्यति। ऑफलाइन कक्षा एषा नास्ति, ऑनलाइन एव अस्ति। ऑनलाइन अर्थात् सब्जेक्ट् माध्यमेन एव एषा कक्षा भविष्यति। तदर्थं कः प्रकारः, सः प्रकारः अचिरेण एव भवद्भ्यः सूचयिष्यते। कियान् भागः अस्य कोशस्य पाठयिष्यते इति चेत् सद्यः प्राक् चिन्तनं तु इत्थं वर्तते यत् भवन्तः सर्वेपि अध्येताराः कोशे प्रवेशं यथा प्राप्नुयुः, भवतां प्रवेशः यथा कोशे स्यात् तथा कोशं भवन्तः स्वयमेव पठितुं यथा शक्नुयुः। कोशस्य कञ्चन श्लोकं स्वीकृत्य तस्य श्लोकस्य अर्थं च कर्तुं यथा भवत्सु सामर्थ्यम् आगच्छेत् तावन् भागः अस्माभिः अस्य ग्रन्थस्य पठनीयः वर्तते। प्रथमे चरणे
वर्गत्रयं पठनीयमिति तु भवतां सविधे पूर्वं सूचितमेव वर्तते, परन्तु अपेक्षानुसारम् अग्रे निश्चयेन भवतां कृते एषा कक्षा यथ उपयोगाय स्यात् तदर्थं सर्वविधोऽपि प्रयासः अस्माभिः करिष्यते। एषा कक्षा कदा इति चेत् प्रतिरविवासरम् एतां कक्षां करिष्यामः मान्याः 11:15 पूर्वाह्णे भारतीयसमयानुसारं। तत्र यदि अपरिहार्य कार्यान्तरवशात् कक्षायां किञ्चित् इतस्ततः परिवर्तनं भवति, नूनमेव सूचनां दद्मः। 45 निमेषाणाम् एषा कक्षा भविष्यति। तस्मात् 15 निमेषाः अन्ते ये भविष्यन्ति तत्र भवतां सन्देहाः, प्रश्नाः, जिज्ञासाः स्वीकरिष्यन्ते, तेषाम् उत्तरं च दास्यते। किञ्च एवमेव वयं कक्षान्ते यथा अद्य कृतं तथा कक्षायाः अन्ते अपि आरम्भे अपि अन्ते अपि ग्रन्थोक्तं मङ्गलं वयं सर्वदा करिष्यामः। तदेव अहं मङ्गलवचनम् अत्र उक्त्वा अधिकं च न उक्त्वा, विशिष्य अग्रे अस्माभिः पठनीयमेव वर्तते, वचसां च अत्र उपसंहृतिं विधाय मङ्गलमुखेन अत्र उपोद्घातसत्रमेतत् समाप्तिं नेष्यामि। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः स श्रिये च। ॐ शं। तर्हि मान्याः भवन्तः आयान्तु, भवतां सादरं स्वागतं वर्तते। भवन्तः तत्र एतां कक्षां प्रति आगत्य अस्माकं एतां कक्षाम् एतत् संस्कृतकार्यं च साफल्यं नेतुं भवदीयं सहयोगं अत्र कुर्वन्तु इति आशास्य सर्वेभ्यः सादरं प्रणामान् विनिवेद्य विरमामि अस्मात् उपोद्घातसत्रात्। ॐ शं नमः।